कुर्वन्ति मूढा मनसो व्यलीकम् प्राणैर्युक्ता ननु ये पुरा ते नाचाप्यस्य कबेर्कादे कञ्चित् पश्याम्यहं गुणं तेष्वयं पाद्यतां दण्डो यैरयं प्रेक्षितः कवि साधुर्वा यदि वा साधु परैरेक्ष समर्पितः प्रवृन्परातं परवान्न दूतो वतन्महिति अपि चास्मिन् हदे राजन्नान्यं पश्यामि केचरम् इहेय पुनरागच्छेत परं पारं महोदते तस्मान्नास्य वदे यत्न कार्यः परपुरञ्जय भवान् शेन्द्रेषु देवेषु यत्नमास्तादुमर्हति अस्मिन् विनष्टे हि न हि तूदमन्यं पश्यामि यस्तौ नरराजपुत्रौ युद्धाय युद्धप्रियदुर्विनीता वद्योज्जयेत् दीर्घपदावरुद्धौ पराक्रममोत्साहमनस्विनी विनां च सुरासुराणाभि दुर्जयेन द्वयामनो नन्दन नैरुदा नाम युद्धाय निर्नाश इदं न युक्ता